श्रीगुरुभ्यो नमः। सर्वेभ्यः सुप्रभातम्। अधुना कक्षाम् आरभामहे। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। तत्कर्म यन्न बन्धाय साविद्याय विमुक्तये आयासाय परं कर्म विद्यान्याशिल्पनैपुणम्। अनुवर्तयन्तु। आम् आचार्य PDF इदं कुर्वन्ति वा? एतावत्पर्यन्तम् अस्माभिः किं चिन्तनं कृतमस्ति इति चेत् अनुकरणं शिष्टाशिष्टप्रतिषिद्धेषु यथा लौकिकवैदिकेषु इति वार्तिकं दृष्टम्। सम्यक् वा? तत्र किं चिन्तितमासीत् इति चेत् यद् शिष्टैः यदनुक्रियते क्षम्यतां शिष्टैः यत् कार्यं क्रियते तस्य यदि अनुकरणं क्रियते तर्हि तत् साधुः भवति। तेन यत् फलं प्राप्तव्यं तत् प्राप्यते। यद् यत् अशिष्टः प्रतिषिद्धं कर्म तद् यदि क्रियते चेत् तद् दोषाय अपि न भवति अभ्युदयाय अपि न भवति। यत्तु अप्रतिषिद्धं कर्म वर्तते तत् क्रियते चेत् अवश्यं तेन दोषः भविष्यति इति एतावत् तत्र इदानीम् अनुकरणस्य विषये चिन्तनं कृतम्। अग्रे पुनः विषमः उपन्यासः इत्यनेन भवद्भिः यः इदानीम् अत्र दृष्टान्तः दर्श्यमानः वर्तते सः अत्र इदानीं न सङ्गच्छते इति विचारः अपि कृतः। सत्यं खलु? तत् समाप्तं खलु? आम् तत्समाप्तम्। तदपि समाप्तमस्ति। तत्र किं चिन्तितम् इति चेत् इदानीं केनचित् ब्राह्मणहननं क्रियमाणं चेत् तस्य अनुकरणं कुर्वन् कश्चन कदलीस्तम्भं छिन्द्यात्, परन्तु तत्र इदानीम् अनुकार्यस्य दुष्टत्वात् अनुकरणं दुष्टं भवत्येव इति नास्ति इति विचारः कृतः। सम्यक् वा? इतः परम् अग्रे आचार्य अग्रिमं पृष्ठं कुर्वन्ति वा? आचार्य अग्रिमं न पृष्ठम् दृश्यते वा? अग्रिमं पृष्ठम् आचार्य। इदमेव खलु? इतोपि अग्रे इदमेव इदमेव वार्तिक। एवमिहापि इदानीं वार्तिकार्थनिरा निरा किं निगमनभाष्यम् इति आरभ्यते इतः परं किमुच्यते इत्युक्ते प्रयोजनखण्डनवादी वदति इदानीम् इतः परं प्रयोजनं यैः इदानीं प्रतिपादितं तत् प्रयोजनं भवितुं नार्हति इति प्रयोजनं यः खण्डयति सः वदति यदि अनुकरणं किं कदलीस्तम्भस्य करोति तर्हि सः पापभाग् न भवति। कश्चन ब्राह्मणहननं करोति तद्दृष्ट्वा यदि केनचित् किं क्रियते कदलीस्तम्भस्य तत्र किं क्रियते छेदनं क्रियते तर्हि सः पापभाक् न भवति, परन्तु यदि तेन ब्राह्मणहननमेव क्रियते तर्हि अवश्यं सः पापभाक् भवत्येव। सम्यक् वा? तद्वदेव यदि केनचित् लुतक इति अपशब्दः प्रयुक्तः वर्तते तस्य इदानीं कश्चिदनुकरणं करोति चेत् सः अपशब्दः एव भवति। यदि ब्राह्मणहननं केनचित् क्रियते तस्य ब्राह्मणहननस्य अनुकरणं कुर्वन् कश्चित् ब्राह्मणहननमेव कुर्यात् तर्हि सः यथा पापभाग् भवति तथा लृतकशब्दः यः वर्तते अपशब्दः तस्य अनुकरणं यदि केनचित् क्रियते तर्हि अवश्यं सः पापभाक् एव भवति, अर्थात् सः अपि अपशब्दः एव भवति। तर्हि यः अनुकरणं करोति सः अपशब्दभाग् भवत्येव खलु इति तस्य आशयः। पङ्क्ति पठन्ति वा एकवारम्? एवमिहापि इत्यतः पठनीयम्।
एवं यः अपि यः एवं कुत्र अस्ति एवं असौ अशब्दं अप्रयुङ्क्ते इति तस्य अपशब्दं प्रयुङ्क्ते आम् अपशब्दं प्रयुङ्क्ते इति तस्य अनुपूर्वन् अपशब्दं प्रयुञ्जीत सः अपि अपशब्दभाक् स्यात्। स्पष्टम्? आम् आचार्य। अग्रे इतः परं किं वदन्ति इति चेत् यः इदानीम् अपशब्दः इति यः उच्यमानः वर्तते कः अनुकार्यः अनुकार्यः अपशब्दः इति कृत्वा तदनुकरणमपि अपशब्दत्वेनैव परिगृह्यते इति इदानीं तैः उच्यमानमस्ति अत्र सम्यक् वा परन्तु नास्ति यः अनुकरणभूतः शब्दः वर्तते सः अपशब्दपदार्थकः न पश्यन्तु किञ्चित् अत्र विषयः गम्भीरः इति न ज्ञातुं शक्यते परन्तु पश्यन्तु तत्र एकं तैः आदौ पङ्क्तिं पठन्ति वा अहम् अनन्तरम् अर्थं वदामि चेत् सम्यक् भवति। अयं तु इतः पठामि वा आचार्य? उपदेशप्रयोजनभाष्यम् अयं तु अन्य अपशब्दपदार्थकः शब्दः यः यद् अर्थः उपदेशः कर्तव्यः न च अपशब्दपदार्थकः शब्दः अपशब्दः भवति अवश्यं च एतदेव विज्ञेयम् यो हि मन्यते अपशब्दपदार्थकः शब्दः अपशब्दः भवति इति अपशब्दः इति एव तस्य अपशब्दः स्यात् न च एषः अपशब्दः। अपशब्दः इति सर्वत्रापि पदं प्रयुक्तमस्ति अत्र। पश्यन्तु अत्र इदानीं किम् उच्यमानमस्ति इत्युक्ते यः अपशब्दपदार्थकः शब्दः वर्तते तदपेक्षया भिन्नः अनुकरणीभूतः शब्दः इति उच्यमानम्। यः अपशब्दपदार्थकः शब्दः अनुकार्यः तदपेक्षया अनुकरणीभूतः यः शब्दः सः भिन्नः। अपशब्दपदार्थकः शब्दः इत्युक्ते किम् इति चेत् अपशब्दः एव पदार्थः वाच्यः यस्य सः अपशब्दपदार्थकः शब्दः इति उच्यते। येन शब्देन अपशब्दः उच्यते सः शब्दः अपशब्दपदार्थकः इति उच्यते। अर्थात् यः इदानीं लुतक इति अनुकार्यः शब्दः वर्तते सः इत्यर्थः। सः इदानीम् अपशब्दः खलु। ऋतक इति वक्तव्ये लुतक इति उच्यमानं तर्हि सः यः लुतकशब्दः वर्तते सः इदानीम् अपशब्दः। ज्ञायमानं वा? तर्हि यः अनुकार्यः तेन अपशब्दपदार्थः उच्यमानः वर्तते इदानीं। तर्हि अपशब्दः पदार्थः यस्य अनुकार्यस्य सः अनुकार्यः यः शब्दः सः अपशब्दपदार्थकः इत्यनेन उच्यते। तर्हि अपशब्दपदार्थकः यः शब्दः वर्तते अनुकार्यभूतः तदपेक्षया अनुकरणीभूतः शब्दः अन्यः भिन्नः इत्यर्थः। किमर्थं तत्र भिन्नः इति उच्यमानमस्ति इति चेत् यः अनुकार्यः सः ऋतक इत्यर्थे प्रयुज्यमानः वर्तते अतः सः अपशब्दः परन्तु यः अनुकरणीभूतः सः तु स्वरूपार्थं बोधयति केवलमिति कृत्वा सः साधुरेव न अपशब्दः इत्यर्थः। स्पष्टम्? किन्तु अयं तु अन्यः अपशब्दपदार्थकः शब्दः अनुकरणापेक्षया भिन्नः वर्तते अपशब्दपदार्थकः शब्दः इत्यर्थः। तदर्थम् उपदेशः कर्तव्यः इत्याशयः। सम्यक् वा? अग्रे उच्यते न च अपशब्दपदार्थकः शब्दः अपशब्दः भवति। अपशब्दपदार्थकः यः शब्दः अस्ति सः अपशब्दः न भवति। अर्थात् यस्य अर्थः अपशब्दः वर्तते तद् बोधकः यः शब्दः सः अपशब्दः न।
किम् अपशब्दपदार्थकः इत्यस्य अर्थः अत्र कः स्वीकर्तव्यः इति चेत् अपशब्दः यः तद् बोधकः यः शब्दः सः अपशब्दः न। अपशब्दबोधकः शब्दः अपशब्दपदार्थकः शब्दः इत्यनेन विवक्षितः अत्र। अर्थात् अनुकार्यं न उच्यमानमस्ति अत्र, अनुकरणम् उच्यमानमस्ति। अपशब्दः येन पदेन बोध्यते, अनुकरणेन खलु अनुकार्यम् इदानीं ज्ञाप्यते। तर्हि यः अनुकरणीभूतः शब्दः सः अपशब्दापेक्षया भिन्नः इत्यर्थः। स्पष्टं वा? न च अपशब्दपदार्थकः शब्दः अपशब्दः, अर्थात् अपशब्दः यः तद्बोधकः यः शब्दः वर्तते सः अपशब्दः न इत्यन्वयः कर्तव्यः। अपशब्दपदार्थकः शब्दः अपशब्दः न भवति इत्यन्वयः। स्पष्टम्? आम् आचार्य। अपशब्दपदार्थकः इत्यनेन अनुकरणः यः सः शब्दः स्वीकर्तव्यः, यतः अनुकरणेन अपशब्दः बोध्यते। अतः सम्यक् वा? अवश्यं चेतदेवं विज्ञेयं यो हि मन्यते अपशब्दपदार्थकः शब्दः अपशब्दः भवति इति, अपशब्दः इत्येव तस्य अपशब्दः स्यात् इति अग्रे उच्यते। यः शब्दः अपशब्दपदार्थं वदति, यः शब्दः अनुकरणीभूतः, पश्यन्तु इदानीं तथा यदि एकम् उदाहरणं वक्तव्यं चेत् एवं वक्तुं शक्यते, गावी इति शब्दः अपशब्दः न। गावी इति शब्दः अपशब्दः न, परन्तु यदि गौः इत्यर्थे उच्यते तर्हि सः अपशब्दः भवति। ज्ञायमानं आचार्य वा? आचार्य अवगतं, किन्तु यदा गावी इति शब्दः गोशब्दस्य गौ शब्दस्य स्थाने उपयोजयामः तदा एव सः अपशब्दः, किन्तु पश्यन्तु अन्यत् पश्यन्तु यदि गौः इति शास्नादिमत् पदार्थः यदि तेन बोधयितुम् इष्टः तर्हि सः अपशब्दः। आम् आचार्य, किन्तु गावी इति शब्दस्य अन्य अर्थः तु अमरकोशे अपि न भवितुमर्हति, अस्तु, यतोहि सः इदानीं अपशब्दः अस्य तु अश्वशब्दं स्वीकुर्वन्तु। अश्व इति शब्दं स्वीकुर्वन्तु। आम् अश्व इति शब्दे वक्तव्ये यदि मया अस्व इति शब्दः प्रयुज्यते तर्हि सः अपशब्दः। आम् परन्तु यदि धनाभावार्थे अस्व इति शब्दस्य मया प्रयोगः क्रियते तर्हि सः साधुः। आम् तर्हि तात्पर्यम् स्वमज्ञातिधनाख्यायाम् इति सूत्रे अस्ति। आम् स्वमज्ञातिधनाख्यायाम् इत्यत्र स्व इति शब्दः यः सः धनं बोधयति, अस्व इत्युक्ते आम् अस्तु धनाभावः इत्यर्थः तत्र। आम् आम् सम्यक् वा? तर्हि तात्पर्यं दृष्ट्वा एव वदामः, वक्तुं शक्नुमः अत्र। अवश्यम्। अस्तु आचार्य, कुत्र धन्यवादः। तात्पर्यमस्ति इति आदाय सः साधुर् वा असाधुः वा इति निर्धारः कर्तव्यः भवति तत्र। अस्तु वा? तर्हि यः आम् शब्दः आचार्य। यः शब्दः शब्दपदार्थं वदति सः शब्दः अपशब्दः न भवति। पदार्थं वदति इति उच्यमानमस्ति। पश्यन्तु, केवलम् आनुपूर्वीं बोधयितुं प्रयुज्यते, न तु तदर्थं बोधयितुं। यदि अपशब्दः स्यात्, अपशब्दपदार्थं यः बोधयति सः शब्दः अपि यदि अपशब्दः स्यात् तर्हि अपशब्दः यः स एव अपशब्दः भवति इति इदानीम् अर्थः बुध्यते। आम् आचार्य, किन्तु अपशब्दप्रयोगः एव न स्यात् तदा। तर्हि आचार्य यः अपशब्दः तस्य तु अर्थवत्वं नास्ति, तर्हि तस्य प्रातिपदिकस्य निर्णयः केन क्रियते? तत् प्रातिपदिकमेव न खलु, अपशब्दः सः। अस्तु, केवलं ज्ञानाय वा अर्थबोधाय एव, तस्य अन्यत् किमपि प्रयोजनम् अन्यत् नास्ति, सत्यं नास्ति। अस्तु आचार्य, अस्तु अस्तु आचार्य। परन्तु यः अनुकरणीभूतः सः तु अर्थवदस्ति। ज्ञायमानं वा? आम् अवगतम्।
यतः अनुकरणं कुर्मः चेत् अनुकरणीभूतः यः सः केवलं स्वरूपं बोधयितुं प्रयुज्यते, कस्मिंश्चित् अर्थे न प्रयुज्यते इति कृत्वा। स्पष्टम्? तदेव आमाचार्य तत्र स्पष्टम्। अग्रे लिख्यते, यो हि मन्यते अपशब्दपदार्थकः शब्दः अपशब्दः भवति इति यः चिन्तयति तस्य मते कथम् अर्थः स्यात् इति चेत् अपशब्दः इत्येव तस्य अपशब्दः स्यात्। इदानीम् अपशब्दः एव किम् अपशब्दत्वेन परिगृहीतः स्यात्। तथा चेत् इदानीम् अपशब्दः इति कृत्वा तस्य प्रयोगः एव न स्यात्। सम्यक् वा? परन्तु प्रयोगः दृश्यते इति कृत्वा किं ज्ञायते, यः अनुकरणीभूतः शब्दः सः अपशब्दः न इति ज्ञायते। न च एषः अपशब्दः इति उच्यते। अतः यः अनुकरणीभूतः सः अपशब्दः न। सम्यक्? प्रदीपे अयमेव अंशः उच्यते अपशब्दः इत्येव इति। अस्य हि गाव्यादयः अपभ्रंशाः वाच्याः। लृतकशब्दः अपशब्दपदार्थकः इति कृत्वा तदनुकरणभूतः यः लृतकशब्दः सः अपशब्दः इति वक्तुं न शक्यते इत्याशयः। सम्यक् वा? तर्हि अत्र इदानीं पदिपे किम् उच्यमानमस्ति इति चेत् अस्य हि गाव्यादयः अपभ्रंशाः। कस्य? गौः इति शब्दस्य। सम्यक् वा? गौः इति शब्दस्य गाव्यादयः ये शब्दाः सन्ति ते अपशब्दाः। ते एव आमाचार्य वाच्याः यस्य शब्दस्य सः अपशब्दः इत्यनेन उच्यते इत्यर्थः। सम्यक्? आमाचार्य तर्हि इदानीं किम् अन्ततो गत्वा सिद्धमिति चेत् लृतकशब्दः अपशब्दपदार्थकः न। तर्हि तत्र लृतकशब्दे अच्कार्यं भवतु इति कृत्वा लकारोपदेशः कर्तव्यः भवति इति प्रयोजनवादिनः आशयः। स्पष्टम् इति भावयामि। अग्रिमं पठन्ति वा? प्रयोजनान्तरभाष्यम् अयं खल्वपि भूयो शब्दः अपरिहार्यः यदर्थः उपदेशः कर्तव्यः साध्वलुकारम् अधीते मध्वलुकारम् अधीते इति। इदानीं तुष्यतुर्जनन्यायः इति प्रायः ज्ञायते एव इति भावयामि। यद्यपि तत् सम्यक् न चेदपि यः दुर्जनः वर्तते सः तुष्टः भवतु इति धिया किं क्रियते, तद् अङ्गीकृत्य गम्यते अस्माभिः। यद्यपि अस्माकं तत्र सम्मतिः नास्ति तथापि तुष्यतुर्जनन्यायेन अस्तु तत् सम्यक् इति स्वीकृत्य गम्यते। पूर्वं किमुक्तं, लृतकशब्दः अपशब्दः इति कृत्वा तद्विषये चिन्तनं क्रियमाणमासीत् इदानीम् अस्माभिः। अस्तु वा? इदानीं किमुच्यते इत्युक्ते तुष्यतुर्जनन्यायेन तदुदाहरणं त्यजन्तु, परन्तु साधुलकारमधीते इति एकः शब्दः वर्तते। किं? साधुलकारमधीते। अयं प्रयोगः लोके दृश्यते। किं? साधुलकारमधीते इति यः प्रयोगः सः लोके दृश्यते इति कृत्वा लोके वर्तते एव इत्यतः अत्र इदानीं लकारः अस्ति, यत्र तत्र अचकार्याणि भवन्तु इति धिया किं कर्तव्यं भवति? उपदेशः अवश्यं कर्तव्यः एव भवति लकारस्य। तत्र लकारमधीते इत्यत्र वर्णात् कारः इत्यनेन लवर्णात् कार इति प्रत्ययः कृतः वर्तते। अतः लुतक इति शब्दः तत्र शब्दवत् अपशब्दः अत्र न भवति इति अनेन ज्ञायमानं वर्तते। यथा तत्र लुतकशब्दः अपशब्दः तथा अत्र लकारशब्दः अपशब्दः न। किमर्थमिति चेत् ल इति शब्दात् कारप्रत्यये कृते लुकार इति शब्दः साधितः वर्तते अत्र वर्णात् कारः इत्यनेन सूत्रेण। तर्हि लकारः तत्र यथा अपशब्दः तथा अत्र किं न क्षम्यतां, लृतक इति शब्दः यथा तत्र अपशब्दः तथा अत्र लकार इति शब्दः न अपशब्दः। वर्णात्कारः इत्यनेन सूत्रेण लुवर्णात् कारप्रत्यये कृते लकार इति शब्दः साधितः। तर्हि साधुलकारमधीते इत्यत्र तु लकारशब्दः साधुरेव वर्तते। अतः साधुलकारमधीते इत्यत्र अचकार्यं भवतु इति धिया लकारोपदेशः कर्तव्यः भवति इत्यर्थः। पश्यन्तु, साधुलकारमधीते इति प्रयोगः लोके दृश्यते। तर्हि तस्य साधुत्वमपि वर्तते। तर्हि साधुत्वात् लकारमधीते इत्यत्र विद्यमानः यः लकारः
तस्य अनुकरणं यदि क्रियते चेदपि सः तत् साधुरेव भवति अनुकरणमपि। तदनुकरणीभूतः यः अयं लकारमित्याह इत्यत्र विद्यमानः लकारः सः असाधुः भवितुं नार्हति। किमर्थम् इति चेत् अनुकार्यम् अत्र साधुरेव। तर्हि अनुकार्यस्य साधुत्वात् अनुकरणमपि साधुरेव इति कृत्वा तत्र कार्यार्थं लकारोपदेशः कर्तव्यः एव इति प्रयोजनान्तरं दृश्यते। स्पष्टम्? स्पष्टम्। आमाचार्य। अग्रे अग्रे पठन्ति वा? कुतः पठनीयमस्ति आचार्य? न दृश्यते अत्र। अग्रे अन्य अन्यथा अस्ति वा? ततः अन्यथा सिद्धिबोधकभाष्यम्। आम् अहं चिन्तितवती अहं पठन्ती आसम् किन्तु न म्यूट् मध्ये आसम्। पठतु अस्तु। पठतु आम्। भगिनि। अन्यथा सिद्धबोधकभाष्यम् क्वस्थस्य पुनरेतदनुकरणं क्लिपिस्थस्य यदि क्लिपिस्थस्य क्लिपेश्च लत्वमसिद्धं तस्य असिद्धत्वादृकार एव अच्कार्याणि भविष्यन्ति। यदि अत्र इदानीं यद् अनुकरणं श्रूयमाणं खलु? आम् श्रूयते। लुतक इति शब्दे यः लकारः वर्तते सः कुत्रतनः लकारः अनुक्रियमाणः इति चेत् क्लिपिस्थः यः लकारः वर्तते तदनुकरणमत्र क्रियमाणम् इति वदामः। इति चेत् तथापि वक्तुं न शक्यते यतः क्लिपिस्थः यः लकारः सः तु तत्र असिद्धः भवति इति कृत्वा लकारावस्थायामेव कार्यं क्रियते, लकारावस्थायां कार्यं नैव क्रियते इति कृत्वा लकारोपदेशः न अपेक्षितः भवति। तर्हि क्लिपिस्थस्य अनुकरणमिदं न सम्यक् वा? अन्यः एव अत्र लकारः वर्तते, अतः असाधोः अनुकरणम् अयं लतकशब्दः इत्यपि वक्तुं न शक्यते। साधुत्वमेव अस्य स्वीकर्तव्यम् इति कृत्वा अत्र इदानीं कार्यार्थं किं कर्तव्यं भवति? लकारोपदेशः कर्तव्यः भवति इत्याशयः। स्पष्टम्? आमाचार्य। अग्रे प्रयोजनभाष्यम् भवेत् तदर्थेन नार्थः स्यात् अयं तु अन्यः क्लिपिस्थपदार्थकः शब्दः यदर्थः उपदेशः कर्तव्यः। वस्थस्य पुनरेतदनुकरणं क्लिपिस्थस्य इति भवेत् तदर्थेन नार्थः स्यात्। भवेत् तदर्थेन नार्थः स्यात् इत्युक्ते क्लिपेश्च लत्वमसिद्धम् इति अस्माभिः प्रक्रियादशायामेव खलु असिद्धत्वं तु उच्यते, प्रयोगदशायां तु नास्ति खलु। तैः इदानीं किम् उक्तं पूर्वमिति चेत् क्लिपिस्थस्य अनुकरणमिदं क्लिपिस्थस्य अनुकरणम् इति कृत्वा तत्र लत्वम् असिद्धं, तर्हि लत्वस्य असिद्धत्वात् ऋकारस्यैव कार्याणि भवन्ति न तु लकारस्य। सम्यक् वा? तर्हि लकारोपदेशः किमर्थं कर्तव्यः इति चेत् तत्र उच्यते क्लिपेः यद् लत्वम् असिद्धं तत्तु प्रक्रियादशायामेव असिद्धं भवति, प्रयोगदशायां तु असिद्धत्वं नास्ति। एवं खलु असिद्धं यत् तत् केवलं प्रक्रियादशायां तावदेव असिद्धत्वम् उच्यते, प्रयोगदशायाम् असिद्धत्वं नास्ति। तर्हि प्रयोगदशायां लकारः सिद्धः एव भवति। तर्हि तत्र अच्कार्याणि यथा भवेयुः तदर्थं लकारोपदेशः कर्तव्यः भवति इत्यर्थः। अवगतं वा? आम् अवगतम्। आमाचार्य। भवेत् तदर्थेन नार्थः स्यात् अयं तु अन्यः क्लिपिस्थपदार्थकः शब्दः यदर्थः उपदेशः कर्तव्यः। स्पष्टं? प्रदीपे तदेव उच्यते प्रयोगस्थस्य इदमनुकरणम्। प्रयोगः यदा क्रियते तदा खलु तदनुकरणं क्रियते अस्माभिः, प्रक्रियादशायां विद्यमानस्य अनुकरणम् अत्र नास्ति। तर्हि प्रयोगस्थस्य इदमनुकरणं क्रियमाणं वर्तते इति कृत्वा प्रयोगे च पूर्वत्रासिद्धम् इति नास्ति इति भावः। पूर्वत्रासिद्धम् इति सूत्रं कुत्र प्रवर्तते?
प्रक्रियादशायामेव प्रयोगदशायां न प्रवर्तते तर्हि प्रक्रियादशायां केवलं तत्र असिद्धत्वम् उच्यते प्रयोगदशायां तु सिद्धत्वमेव अस्ति इति कृत्वा साधुलकारमधीते इति यदनुकुर्वन् तत्र लकारे अचकार्यम् अपेक्षितमिति कृत्वा किमपि तत्र कर्तव्यं लकारस्य उपदेशः कर्तव्यः एव भवति खलु इति इदानीं पुनः प्रतिपादितम् स्पष्टम् आम् स्पष्टम्। एतावत् भवतु अग्रिमं श्वः अनुवर्तयामः अधुना समापयामः। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोतं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। तत्कर्म यन्न बन्धाय साविद्याय विमुक्तये आयासाय परं कर्म विद्यान्या शिल्पनैपुणम्।